अस्मत् श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। चूडामणीकृतविधुः वलयीकृतवासुके भवो भवतु भव्याय लीलाताण्डवपण्डितः। अद्य चिन्तनविषयः अभावः, अभावानां भेदः। अभावस्तु द्विधा संसर्गान्योन्याभावभेदतः प्रागभावस्तथा ध्वंसोऽप्यत्यन्ताभाव एव च। एवं त्रैविध्यमापन्नः संसर्गाभाव एष्यते इति कारिका वर्तते। अस्माकं तर्कसङ्ग्रहमूले अभावः चतुर्विधः इति पठितं खलु। प्रागभावः, विध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावः इति। अत्र किं वदति, अभावः तु द्विविधम् इति उक्तं। द्विविधम् इत्युक्ते संसर्गाभावः, अन्योन्याभावः इति भेदः वर्तते। किमर्थम् एवम् उक्तम् इत्युक्ते संसर्गाभावे एव अन्ये त्रयः भेदाः, अन्ये त्रयः अभावाः, अन्ये त्रयः अभावाः तत्र अन्तर्भूताः भवन्ति। प्रागभावः, तदा प्रध्वंसाभावः, अत्यन्ताभावः अपि एव च। एवं त्रैविध्यम् आपन्नः, त्रिविधरूपं भवति संसर्गाभावः इति। संसर्गाभावः इत्युक्ते किं भवति? प्रागभावः अपि संसर्गाभावे एव अन्तर्भूतः भवति, ध्वंसः अपि संसर्गाभावे एव अन्तर्भूतः भवति, अत्यन्ताभावः अपि संसर्गाभावे अन्तर्भूतः भवति। अत्र वैलक्षण्यं किं भवति? संसर्गाभावः, अन्योन्याभावः कथम् अन्यद् भवति, अन्ये त्रयः कथं संसर्गाभावे आगच्छन्ति इत्युक्ते संसर्गाभावः केनचित् सम्बन्धेन यः अभावः बोध्यते सः संसर्गाभावः इति उच्यते। भूतले घटः नास्ति इति वदामः। भूतले घटः केन सम्बन्धेन वर्तते? संयोगसम्बन्धेन खलु। संयोगसम्बन्धेन भूतले घटः नास्ति इति तत्र संयोगसम्बन्धेन तत्र अभावः विद्यते। तदैव यदि वदामः घटः इत्युक्ते कपाले घटः वर्तते इति चेत् कपाले घटः कथम् उत्पद्यते? समवायसम्बन्धेन, प्रागभावः खलु। प्रागभावः इत्यत्र समवायसम्बन्धेन यदा उत्पद्यते, प्रागभावः समवायेन प्रागभावः तत्र न वर्तते इति कारणं। अतः समवायसम्बन्धं वा संयोगसम्बन्धं वा एवं च सम्बन्धेन यः अभावः बोध्यते सः संसर्गाभावः भवति। अन्योन्याभावः तु कथं भवति? सम्बन्धराहित्यं वर्तते तत्र, किन्तु तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताक अभावः अन्योन्याभावः इति अस्माभिः पठितं। तादात्म्यसम्बन्धः यदा घटः पटो न इति वदामः, उभयत्र अन्योन्यस्य अभावः। घटे घटस्य अभावः, पटे पटस्य अभावः, अन्योन्यस्य अभावात् अन्योन्याभावः। घटो पटो घटो न इति अन्योन्यस्य, घटो पटो न, पटो घटो न इति अन्योन्यस्य अभावः तत्र वर्तते, अतः अन्योन्याभावः। प्रागभावः, संसर्गाभावः इत्युक्ते अन्योन्याभावभेदेन अभावः द्विविधः भवति। संसर्गः तादात्म्य अतिरिक्त संसर्गावच्छिन्न प्रतियोगिताकः, संसर्ग तादात्म्य अतिरिक्त संसर्गावच्छिन्न प्रतियोगिताकः अभावः यद्वर्तते तस्य प्रतियोगिताक अभावः भवति संसर्ग अभावः। अन्योन्याभावः इत्युक्ते तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताक अभावः भवति। प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः इति त्रैविध्यं वर्तते संसर्गाभावस्य। तदा तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताकः अन्योन्याभावः इति वर्तते। तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिताक अभावः अन्योन्याभावः इति वदामः चेत् तदा तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिता यस्य सः अन्योन्याभावः, तादात्म्यसम्बन्धेन घटः स्वस्मिन्नेव वर्तते, अन्यत्र तु न वर्तते खलु। अतः तादात्म्यसम्बन्धेन घटादेः अभावः किं भवति? अन्योन्याभावः भवति।
अतः यस्य अभावः सः तस्य अभावस्य प्रतियोगी खलु। स च प्रतियोगितावच्छेदकीभूतघटत्वादिमत् घटादिकं विहाय अन्यत्र वर्तते। यस्य अभावः स तस्य अभावस्य प्रतियोगी इति खलु। तन्निष्ठा प्रतियोगिता च धर्मसम्बन्धाभ्याम् अवच्छिन्ना। ध्वंसप्रागभावयोः प्रतियोगिता सम्बन्धावच्छिन्ना कदापि न भवति। ध्वंसप्रागभावयोः प्रागभावः इत्युक्ते किं भवति? जन्य अभावत्वं ध्वंसत्वम्। एवमेव जन्य अभावत्वं ध्वंसत्वं। प्रागभावः इत्युक्ते विनाशि अभावत्वम्। इदानीं संसर्गाभावत्वम् अन्योन्याभावः भिन्न अभावत्वं। भिन्न अभावत्वम् इत्युक्ते संसर्गाभावः अन्योन्य अभाव भिन्न अभावत्वम्। अन्योन्य अभावत्वं तादात्म्यसम्बन्धावच्छिन्न प्रतियोगिता अभावत्वम् इति वर्तते। तदा विनाशि अभावत्वं प्रागभावत्वम् इत्युक्तम्। अस्माकं किमुच्यते? अनादि स्वान्तः प्रागभावः इत्येव पठितं खलु। अनादि इत्युक्ते आदिः यस्य आदिः नास्ति। प्रागभावः अनादि प्रभृति वर्तते एव, किन्तु यदा तस्य घटस्य अभावस्य प्रतियोगिनः उत्पत्तिः भवति तत्क्षणमेव प्रागभावः नश्यति। अतः यत्र विनाशि वर्तते तत्र विनाशि अभावत्वं वर्तते, तत् प्रागभावत्वम् इत्युक्तं। विनाशि अभावत्वं प्रागभावत्वं। ध्वंसे अतिव्याप्तिवारणाय विनाशित्वम् इति विशेषणं तत्र दत्तम्। अभावत्वम् इत्युक्ते अभावत्वं प्रध्वंसाभावेपि भवितुम् अर्हति। सर्वत्र अन्याभावेष्वपि अभावत्वं भवितुम् अर्हति खलु। अतः विनाशि अभावत्वम् इत्युक्तं। विनाशि अभावत्वं प्रागभावे एव वर्तते, अन्यत्र न वर्तते। अतः विनाशित्वम् इत्येव वदामः। अभावत्वं किमर्थम् इत्युक्ते घटादौ अतिप्रसक्तिवारणाय अभावत्वम् अस्माकं देयम् आवश्यकं भवति। प्रागभावसिद्धौ प्रमाणं घटः भविष्यति इति प्रतीतिः अस्माभिः भवति। जन्याभावत्वं ध्वंसत्वं। प्रध्वंसाभावः इत्युक्ते जन्याभावत्वं ध्वंसत्वम् इति। प्रागभावे अतिव्याप्तिवारणाय जन्यत्वम् इति विशेषणम्। अत्रापि अभावत्वम् इति वदामः, प्रागभावे भवति खलु। अतः जन्य अभावत्वं। यथा प्रागभावः जन्यं नास्ति, अनादि प्रभृति वर्तते, किन्तु प्रध्वंसाभावः उत्पद्यते, जन्यम् अस्ति, किन्तु स्वान्तः न अनन्तः, अन्तः नास्ति। उत्पद्यते किन्तु अन्तः नास्ति। अतः जन्य अभावत्वं ध्वंसत्वम् इति। घटादौ अतिव्याप्तिवारणाय अभावत्वम् इति, प्रागभावे अतिव्याप्तिवारणाय जन्यत्वमिति अपि अत्र विशेषणं दत्तम् आसीत्। घटः ध्वस्तः इति प्रतीतिः यदा वर्तते तदेव प्रध्वंसाभावत्वं वर्तते। अत्यन्ताभावः इत्युक्ते नित्यसंसर्गाभावत्वम् अत्यन्ताभावत्वम् इत्युक्ते। नित्यसंसर्गाभावत्वम् इत्युक्ते नित्यत्वं नाम किं? प्रागभावप्रतियोगित्वे सति ध्वंस अप्रतियोगित्वं। नित्यत्वं नाम किं भवति? प्रागभावप्रतियोगित्वे सति नित्यध्वंस अप्रतियोगित्वं। ध्वंसं तत्र न भवति नित्यम् इत्युक्ते। प्रागभावप्रतियोगित्वं वर्तते, नित्यसंसर्गाभावत्वम्। अतः किं वर्तते अत्र? नित्यत्वे सति संसर्गाभावत्वम् इत्यपि वक्तुं शक्यते। यतः संसर्गाभावत्वं नाम अन्योन्याभावभिन्नत्वम् अभावत्वं, भावभिन्नत्वम् अभावत्वम् इत्यपि वक्तुं शक्यते। तदा किमुच्यते? यत्र तु भूतलादौ घटादिकम् अपसारितं पुनः आनीतं च तत्र घटकालस्य सम्बन्ध अघटकत्वात् अत्यन्ताभावस्य नित्यत्वेपि घटकाले न घट अत्यन्त बुद्धिः, अत्यन्ताभाव बुद्धिः इत्युक्तम्। यदि घटाभावं नित्यम् इति वदामः, यत्र भूतलादौ घटादिकम् अपसारितं, प्रथमं भूतले घटाभावः दृश्यते, तदनन्तरं भूतलादौ घटादिकम् अपसारितम्
अपसारितम् इत्युक्ते तत्र घटः तदानीं नास्ति, तदा तत्र अभावः वर्तते। यदा अभावः नित्यत्वम्, अभावे नित्यत्वं वर्तते चेत् भूतले तत् सम्बन्ध अभावात् भूतलवृत्ति घटसंयोगकालस्य अत्यन्ताभावो प्रतिबन्धकत्वात् च तत्र न घटात्वाभावबुद्धिः इति तेन उच्यते। नैयायिक एकदेशना किं वदन्ति, तत्र घटाभावस्य नित्यत्वेपि भूतले तत्सम्बन्धाभावात्, यत्र तु भूतले घटाभावस्य नित्यत्वं यदि अभावः नित्यत्वेन वर्तते चेत् पुनः घटः आनीतं चेत् तत्र अभावः एव खलु प्रतीयेत, तत्र पुनः घटस्य प्रत्यक्षं कथं भवति इत्युक्तौ तदा यत्र कालत्रयेपि प्रतियोगी न स्यात् तत्र अत्यन्ताभावः। अत्र तु प्रतियोगिनः घटादेः कदाचित् सत्त्वात् तत्र अत्यन्ताभावः नास्ति, यतः कालत्रयेपि घटाभावः इति वक्तुं न शक्यते, पुनः आनीतम् इदानीम् अस्माकं प्रत्यक्षं भवति, भूतलः घटाभावः घटवत् इति प्रत्यक्षं भवति। तत्र घट यदि अपसारितं चेत् घटाभावः वर्तते, यद्यपि अभावः नित्यरूपः तदा तदनन्तरमपि अभावः वर्तते इति वदामः चेदपि तत्र घटकालस्य सम्बन्ध अघटकत्वात् अत्यन्ताभावस्य नित्यत्वेपि घटकाले यदा घटः पुनः आनीतं भवति घटकाले तु तत्र घट अत्यन्ताभावबुद्धिः अस्माकं न भवति इति वदन्ति। तत्र उत्पादविनाशशाले चतुर्दोयम् अभावः इति केचित्। नैयायिके एव एकदेशना किं वदन्ति, नित्यप्रतियोगिका अभावः अत्यन्ताभावः, नित्य प्रतियोगिता का अभावः सामयिक अभावः, उत्पादविनाशशाली अभावः भवति सामयिक अभावः, प्रागभावध्वंसो च इति संसर्गाभावस्य चातुर्विध्यम् इति ते स्वीकुर्वन्ति। सामयिक अभावः इत्युक्ते तत्तत् समये अभावः प्रतीयते, तत् यदा घटम् अस्ति चेत् भूतलं घटवत् इति प्रतीयते, तत् यत् समये घट अभावः दृश्यते चेत् तत्तत् समये घटाभावः प्रतीयते इति तेषां सामयिक अभावः इति एकम् अन्यत् तृतीयः अभावः अपि चतुर्थः अभावः अपि स्वीकृतं, चातुर्विध्यम् इति स्वीकुर्वन्ति। तदेव उक्तम् मुक्तावलीकारेण, तत्र उत्पादविनाशशाली चतुर्दोयम् अभावः इति केचित् इति। अत्र ध्वंसप्रागभावयोः अधिकरणे न अत्यन्ताभावः इति प्राचां मतं। प्राचाम् इत्युक्ते प्राचीनानां मते तु अत्र ध्वंसप्रागभावयोः अधिकरणे अत्यन्ताभावः नास्ति। यदि श्यामघटे रक्तः नास्ति, रक्तघटे श्यामः नास्ति इति धीश्च प्रागभावं ध्वंसं च अवगाह्यते, न तु तदत्यन्ताभावः तयोर्विरोधात्। यदा तेषां प्राचीनानां मते किं वदति, ध्वंसप्रागभावयोः अधिकरणे अत्यन्ताभावः न इति तेषां। यदि घटः अस्ति, श्यामवर्णः वर्तते, पाकानन्तरं यदा पाकजं भवति खलु तदा तदनन्तरं रक्तरूपेण परिवर्तते, तत्र किं भवति, रक्तस्य प्रागभावः वा दृश्यते श्यामघटे, या रक्तध्वंसः वा दृश्यते, किन्तु रक्तस्य अत्यन्ताभावः न अस्ति इति। श्यामघटे रक्तः नास्ति, रक्तघटे श्यामः नास्ति इति धीश्च एतद् बुद्धिः ज्ञानं च प्रागभावं ध्वंसं च अवगाहति। प्रागभावम् इत्युक्ते यत्र रक्तघटः नास्ति चेत् तत्र रक्तस्य प्रागभावः वा स्वीक्रियते या रक्तध्वंसः वा स्वीक्रियते। तदेव यत्र श्यामघटः नास्ति तत्र श्यामघटस्य श्यामवर्णस्य श्यामरूपस्य प्रागभावः वा स्वीक्रियते या श्यामरूपस्य ध्वंसः वा स्वीक्रियते, किन्तु तत्र न तु तद् अत्यन्ताभावं, यतः तयोः विरोधात् प्रागभावप्रध्वंसयोः विरोधात् तत्र एवम् अत्यन्ताभावः न स्वीक्रियते न प्रतीयते इति उच्यते। येषां मते एवम् अस्ति। यतः किं वदन्ति ते, तयोर्विरोधः तेषाम् अभावः समन्वितः, प्रागभावः नास्ति, ध्वंसः नास्ति, प्रतियोगिनी नास्ति इति प्रत्ययः समन्वितत्वात् अभिन्नाः भवन्ति। यदा पृथिव्याम् उत्पत्तेः पूर्वं रूपस्य प्रागभावः वर्तते, उत्पत्त्यनन्तरं रूपं वर्तते, पश्चात् रूपध्वंसः अपि भवति।
अतः रूपप्रागभावयोः रूपप्रागभावो नास्ति इति प्रत्ययः वायुवादिषु एव जायते, पृथिव्यादिषु न जायते। यदा तत्रैव रूपं नास्ति इति प्रत्ययः, यदा वायुरूपं नास्ति इति अस्माकं प्रत्ययः विश्वासः अस्ति तत्र। अतः रूपध्वंसः नास्ति इति प्रत्ययोऽपि, वायोरूपः अपि नास्ति, रूपध्वंसः अपि नास्ति इति वयं जानीमः। किन्तु रूपप्रागभावस्य पृथिव्यादि त्रिषु सत्त्वात्, रूपस्य प्रागभावं कुत्र वर्तते? पृथिव्यां वर्तते, जले वर्तते, पृथिव्यां तेजसि वर्तते प्रागभावः सत्त्वात्। प्रागभावः नास्ति इति अभावः वायुवादिषु एव भवति। अन्यत्र रूपप्रागभावः वर्तते, अन्यत्र इत्युक्ते पृथिव्यादित्रिषु वर्तते। तेषां समनीतत्वात् आधेयत, एकस्य एव अभावस्य इति रूपप्रागभावः, तदनन्तरं रूपम् उत्पद्यते, तदनन्तरं रूपध्वंसः भवति इति त्रयः प्रतियोगिनः वर्तन्ते। अनियोगिना सह अनवस्थादोषः वर्तते खलु। अतः पृथिव्यादित्रिषु रूप अत्यन्ताभावः अस्माकं कथमपि न लभ्यते। रूपं वर्तते एव, रूपस्य प्रागभावः वा वर्तते, या रूपं वा वर्तते, या रूपस्य प्रध्वंसाभावः वा वर्तते, रूपस्य अत्यन्ताभावस्तु कथमपि न लभ्यते। यतः कालत्रये कश्चन अभावस्तु स्यात्, कस्यचित् प्रतियोगिनः अधिकरणे सत्त्वात् पृथिव्यादिषु रूपस्य अत्यन्ताभावः ददाति। वायौ कथं वर्तते इत्युक्ते वायौ तु अन्यत्र, तत्र रूपमेव नास्ति प्रतीयते खलु, रूपस्य प्रागभावः अपि नास्ति, तदनन्तरमपि रूपः नास्ति, रूपध्वंसः अपि नास्ति, रूपमेव वायौ नास्ति इति प्रतीयते। किन्तु पृथिवी अप् तेजसि रूपस्य प्रागभावः, तेषां रूपं वर्तते खलु, ते रूपं यत्र वर्तते रूपस्य प्रागभावः अपि भवितुम् अर्हति, रूपस्य ध्वंसोऽपि भवितुम् अर्हति। अतः कस्यचित् प्रतियोगिनः अधिकरणे सत्त्वात्, यदि अधिकरणे रूपं वा वर्तते, रूपस्य प्रागभावः वर्तते, या रूपस्य ध्वंसभावः वा वर्तते, कस्यचित् अधिकरणे सत्त्वात् पृथिव्यादित्रिषु रूपस्य अत्यन्ताभावः कदापि न लभ्यते इति अवगाते। नव्यास्तु किं वदन्ति? नव्यास्तु तत्र विरोधे भानाभावात् ध्वंसादिकाल अवच्छेदेनापि अत्यन्ताभावः वर्तते इति प्राहुः। नव्याः किं वदन्ति? नवीन नैयायिकास्तु ध्वंसप्रागभावयोः प्रतियोगी अत्यन्ताभावेन सह विरोधे बाधकम् इत्यत्र प्रमाणमेव नास्ति। कथं भवान् वक्तुं शक्यते? यस्मिन् काले यत्र श्यामघटादौ रक्तादिध्वंसः वर्तते, रक्तादिप्रागभावः वा वर्तते, तादृशकालावच्छिन्नविशिष्टेपि घटे रक्तस्य अत्यन्ताभावः वर्तते एव खलु इति तेषां वादः। सर्वेषां मध्ये तु यः प्रश्नः वर्तते, अभावस्य अधिकरणतात्मकैव अस्तु, नव्यास्तु किं वदति? तत्र विरोधः विरोधे भानाभावात्, तयोर्विरोधः किमर्थं न सिद्ध्यति? तत्र भानाभावात् इत्यपि उक्तं, कुत्रचित् मानाभावात् इत्युक्ते प्रमाणमेव नास्ति। मानाभावात् ध्वंसादिकाल अवच्छेदेन अपि अत्यन्ताभावः वर्तते एव, नास्ति इति वक्तुं न शक्यते इति नव्याः वदन्ति। नन्वस्तु अभावानाम् अधिकरणात्मकत्वं लाघवात् इति चेत्, इत्युक्ते सर्वेषां मध्ये यः प्रश्नः वर्तते, अभावस्य अधिकरणतात्मकैव अस्तु, केवल अधिकरणतादेव नास्ति इति प्रत्युपपत्तेः अभावः न अतिरिक्तः पदार्थः, अधिकरणादेव नास्ति इति प्रत्ययः उत्पद्यते इति कारणादेव अभावः इति अतिरिक्तः पदार्थः स्वीकरणीयं वा? अत एव उक्तं नन्वस्तु अभावानाम् अधिकरणात्मकत्वं लाघवात् इत्युक्ते इति चेत् न, अधिकरणानि द्रव्यादीनि क्लिप्तानि खलु, तेषामेव अभावत्वं भवतु। यत्र द्रव्यं वर्तते तत्रैव द्रव्याभावः भवतु, यत्र गुणं वर्तते तत्रैव गुणाभावः भवतु, यत्र कर्म वर्तते तत्रैव कर्माभावः इति भवतु। अतिरिक्तः अभावः पदार्थः किमर्थं कल्पनीयः इति तेषाम् आशयः। भूतले घटः नास्ति, पर्वते घटः नास्ति इत्यादिषु प्रतीतयः भवन्ति खलु, तत्र घटत्वावच्छिन्न प्रतियोगिता निरूपित अनियोगितात्मकसम्बन्धकल्पनायाः एवं प्रतियोगितासम्बन्धः अनियोगितासम्बन्धः एवमादीनि कल्पनायाः तत्र अभावस्य अनन्त अधिकरणसम्बन्धकल्पनात् तत्र अभावस्य पुनः द्रव्यं द्रव्याभावं गुणाभावं कर्माभावम् इति
अनन्त अधिकरणसम्बन्धकल्पनात् अधिकरणानि अनेकं भवति अस्माकं मते तु किं भवति यदि प्रागभावः भवति यत् रूपं तद् भवति अन्यथा प्रत्युसाभावः भवति अत्र तु द्रव्यं द्रव्याभावः गुणं गुणाभावः कर्म कर्माभावः द्रव्यगुणकर्म सामान्यविशेषसमवाय सर्वत्रापि एव भवति अनन्तादि अभावस्य अनन्त अधिकरणसम्बन्धकल्पनात् गौरवमेव भवति अतः धर्मकल्पनापेक्षया धर्मिकल्पना सर्वदा लघीयः स्यात् न अनन्त अधिकरणात्मकत्वकल्पनापेक्षया अतिरिक्तकल्पनायाः लघीयत्वात् इति नैयायिकानां मतिः यदि द्रव्ये एव द्रव्याभावः वदन्तु गुणे एव गुणाभावः वदन्तु कर्मण्येव कर्माभावः वदन्तु सामान्ये एव सामान्याभावः विशेषे एव विशेषाभावः समवाये एव समवायाभावः इति वक्तुं शक्यते वा इत्युक्ते वक्तुं शक्यते किन्तु एकैकस्यापि अनन्त अधिकरणानां कल्पना तत्र भवेत् तादृश अधिकरणात्मककल्पनापेक्षया अतिरिक्तकल्पनया अभावः इति स्वीक्रियते चेत् तत् लघेयः भवति नैयायिकाः सर्वदा लघुप्रियाः भवन्ति गौरवं न स्वीकुर्वन्ति अतः एवञ्च आधार आदेयभावः अपि उत्पद्यते एवम् अभावस्वीकरणे किं भवति एवञ्च आधार आधेय अभावः अपि अस्माकम् आधार आधेयभावः अपि सिद्ध्यते अभावः नास्ति क्षम्यताम् आधार आधेयभावः अपि उपपद्यते यदा भूतले घटः नास्ति इति वदामः तदा भूतलात्मक अधिकरणस्य घटाभावात्मक आदेयस्य च सम्बन्धः तत्र उत्पद्यते सम्बन्धः कल्पितुं शक्यते एवञ्च तत्तच्छब्दगन्धरसादि अभावानां प्रत्यक्षत्वम् अपि उपपद्यते इत्युक्तं तदा अभावस्य अतिरिक्तपदार्थस्वीकारे किं भवति शब्दं वर्तते गन्धः वर्तते रसः वर्तते यत्र श्रोतेण शब्दाभावं जानामि घ्राणेन गन्धाभावं जानामि तथा रसनया रसाभावं जानामि इत्यादि प्रत्यक्षप्रतीतिसिद्धयः क्रियाभावस्य प्रत्यक्षविषयत्वम् उपपद्यते तत्र नास्ति तत् क्रिया नास्ति इति तत्र प्रत्यक्षत्वम् उपपद्यते शक्यते तत्तच्छब्दगन्धरसादि अभावानां शब्दे श्रोत्रे शब्दः नास्ति तत्र घ्राणे गन्धः नास्ति रसनायां रसः नास्ति इति अभावानां प्रत्यक्षमपि आधारादेयभावेन प्रत्यक्षत्वमपि कल्पयितुम् उपपादयितुं शक्यते अन्यथा यदि न स्वीक्रियते चेत् तत्तदधिकरणानां तत्तदिन्द्रियग्राह्यत्वात् प्रत्यक्षत्वं न स्यात् अत्र अस्माकं येन इन्द्रियेण या व्यक्तिः गृह्यते तेनैव इन्द्रियेण तद्गता जातिः तदभावस्य गृह्यते इति अस्माकं नियमः अस्ति खलु अन्यथा तत्तदधिकरणानाम् इत्युक्ते शब्दाभाव गन्धाभाव रसाभाव अधिकरणानां तत्तदिन्द्रियग्राह्यत्वात् श्रोत्रेन्द्रिय घ्राणेन्द्रिय रसनेन्द्रिय अग्राह्यत्वात् तत्र ग्राह्यत्वं न भवति यतः तत्तदधिकरणानां तत्तदिन्द्रिय अग्राह्यत्वात् यदा अभाव अधिकरणं वयं न स्वीकुर्मः अतिरिक्तेन अभावं न स्वीकुर्मः चेत् तदा किं भवति तेषाम् इन्द्रिय अग्राह्यत्वात् तत्र अभावानां प्रत्यक्षत्वं न भवति एतेन ज्ञानविशेष कालविशेषादि आत्मकत्वम् अभावस्येति प्रत्युक्तम् अप्रत्यक्षत्वात् आपत्तेः अतः एवं यदि वयं न स्वीकुर्मः अभावम् अतिरिक्तपदार्थत्वेन तदा किं भवति असङ्ख्यासु ज्ञानव्यक्तिषु ज्ञानानि अनेकाः भवन्ति खलु असङ्ख्यासु ज्ञानव्यक्तिषु तदैव असङ्ख्यासु कालव्यक्तिषु च कल्पनायां गौरवमेव भवति आधारादेयभावः अपि तत्र न विद्यते अतः प्रत्यक्षत्वमपि न भवति अभावस्य अस्वीकारे एवं दोषाः भवन्ति अभावस्य अस्वीकारे किं भवति अनेकज्ञानव्यक्तिषु असङ्ख्यासु कालव्यक्तिषु एवं कल्पनायां गौरवमेकं भवति द्वितीयं किम् इत्युक्ते आधारादेयभावः एव न उपपद्यते तृतीयं किं तेन किं भवति आधारादेयभावः न उपपद्यते अनुपपद्यते तदा अप्रत्यक्षत्वापि प्रत्यक्षत्वं न भवति तत्र अप्रत्यक्षत्वात्
आपत्तिः अपि तत्र वर्तते अभावस्य अप्रत्यक्षत्वं गन्धाभावः अहं जानामि श्रोत्रेन्द्रियेण शब्दाभावं जानामि तदा घ्राणेन्द्रियेण गन्धाभावं जानामि तदा रसनेन्द्रियेण एवं गन्धरसनेन्द्रियेण रसाभावं जानामि इत्यादि विषयानि अभावाः अस्माकं प्रत्यक्षत्वे एव न भवन्ति अतः कल्पनागौरवापेक्षया अतिरिक्तः एकः अभावः नैयायिकैः स्वीक्रियते न च एवम् अभावस्यापि एतत्पर्यन्तम् अभावविषये उक्तम् आसीत् किन्तु यदा अस्माकं समवायविषये चिन्तितम् आसीत् तदा तु अभावविषये अपि तत्र किञ्चित् उक्तमस्ति तदपि अत्र चिन्तयामः तत्र न चैवम् अभावस्यापि वैशिष्ट्यं सम्बन्धान्तरं सिद्ध्येत् इति वाच्यं तस्य नित्यत्वे भूतले घटानयनानन्तरमपि घटाभावबुद्धिप्रसङ्गात् घटाभावस्य तत्र सत्त्वात् तस्य च नित्यत्वात् इति यदा समवायसम्बन्धे यदा वैशिष्ट्यम् अस्माभिः लघु भवति इति कल्प्यते तदा पूर्वपक्षे किं वदति अभावस्यापि तदेव वैशिष्ट्यं सम्बन्धान्तरं सिद्ध्येत् कल्प्यताम् इति उक्तं तदा न वाच्यम् एवं तु न वाच्यं यतः अत्र वैशिष्ट्यसम्बन्धान्तरम् अभावे कल्पयितुं न शक्यते यतः तस्य नित्यत्वे भूतले घटानयनानन्तरमपि घटाभावबुद्धिप्रसङ्गात् यदि किं भवति एकं घटाभाववत् भूतलम् इत्याकारकविशिष्टबुद्धिः विशेषणविशेषसम्बन्धविषया विशिष्टबुद्धित्वात् इत्यनुमानात् तथा किं भवति वैशिष्ट्यसम्बन्धान्तरं भूतलादौ वैशिष्ट्यम् अतिरिक्तपदार्थरूपं सिद्ध्येत् अभावादिकर्ण्योः अतिरिक्तपदार्थात्मकवैशिष्ट्यं तस्य नित्यत्वपक्षे अङ्गीक्रियमाणे सति भूतले घट आनयनानन्तरमपि घटाभावबुद्धिप्रसङ्गात् यदि घटः अपसारितं पुनः आनयनानन्तरमपि तत्र घटाभावबुद्धिरेव स्यात् घटाभावः यदा तदेव बुद्धिः स्यात् अतः तत्र वैशिष्ट्यसम्बन्धान्तरम् अत्र अभावे न कल्पनीयं भवति अन्यत् किं भवति यदा घटाभावभूतलयोः यः वैशिष्ट्यसम्बन्धः तस्य नित्यत्वात् वैशिष्ट्यसम्बन्धः नित्यत्वात् घटानयने सत्यपि नाश असम्भवात् अभावस्य नाशः न भवति खलु घट आनयनानन्तरम् अतः भूतले घटाभावात्मकस्य सम्बन्धिना प्रतीतिः आपद्येत अतः ननु तत्र वैशिष्ट्यस्य तत्र सत्त्वेपि घटानयनकाले घटाभावस्य असत्त्वात् घटाभावाभावस्य घटात्मकस्य सत्त्वात् घटाभाववत्ता बुद्धिं प्रति घटाभावाभावात्मकस्य घटस्य सत्त्वदशायां घटाभाववत् भूतलम् इति बुद्धिः न स्यात् इत्यत्र आह घटाभावस्य तत्र सत्त्वात् घटाभावस्य तत्र सत्त्वात् घटानयनानन्तरमपि घटाभावबुद्धिप्रसङ्गात् घटः आनीतं तदापि यदि वैशिष्ट्ये वर्तते अभावः इति चेत् तस्य च नित्यत्वात् घटाभावबुद्धिः नश्यति न नित्यत्वात् अतः सर्वदा एव भूतले घटाभावः एव प्रतीयेत इति आपत्तिः स्यात् तत्र घटानयनदशायां घटवति भूतले तत्र सत्त्वात् अन्यथा देशान्तरेपि तत् प्रतीतिर्न स्यात् वैशिष्ट्यस्य च तत्र सत्त्वात् अन्यथा यदि घट अत्यन्ताभावः नित्यः न स्वीकुर्मः अनित्यः इति स्वीकुर्मः तदा देशान्तरेपि इत्युक्ते घटशून्यदेशेपि तत् प्रतीतिः घटः अस्ति सर्वदा घटाभाव तदा तत् प्रतीतिः घटाभावत् भूतलम् इति प्रतीतिः न स्यात् सर्वदा भूतलं घटवदित्येव प्रतीतिः जायेत अतः अभावे वैशिष्ट्यबुद्धिः न स्यात् न स्वीक्रियते वैशिष्ट्यस्य च तत्र सत्त्वात् तदा मम तु घटे पाकरक्तदशायां श्यामरूपस्य नष्टत्वात् न तद्वत्ता बुद्धिः इत्युक्ते मम तु घटे रक्ततादशायां श्यामरूपस्य नष्टत्वात् न तद्वत्ता बुद्धिः वैशिष्ट्यस्य तत्र सत्त्वात् घटाभावस्य नित्यत्वेन तत्सम्बन्धस्य नित्यत्वाभ्युपगमेन तत्र भूतले सत्त्वात् विद्यमानत्वात् किं भवति घटाभावबुद्धिः आपद्यते खलु तत्र तदेव
मते इत्युक्ते नैयायिकस्य मते घटे इत्युक्ते आमघटे मम तु इत्युक्ते नैयायिकमते घटे इत्युक्ते आमघटे पाकरक्तदशायां विलक्षणतेजसंयोगेन जायमान रक्तरूपवत्ता काले यदि श्यामः घटः पाकानन्तरं रक्तरूपेण परिवर्तनं भवति खलु तदा जायमान रक्तरूपवत्ता काले श्यामरूपस्य तदा आमसामायिक कृष्णरूपस्य नष्टत्वात् तत्र नश्यति इति वक्तुं शक्यते अतः न तद्वत्ता बुद्धिः श्यामः घटः इति न लौकिकप्रत्यक्षं भवति यदि वैशिष्ट्य तदा अस्माकं नैयायिकमते श्यामरूपः रक्तरूपेण परिवर्तते इत्यत्र तत्र श्यामरूपमेव सर्वदा वर्तते इति अभावः नित्यत्वात् इति वक्तुं न शक्यते यतः पाकरक्तदशायाम् अस्माकं मते तु आमघटे प्रकृते श्यामप्रतियोगिकत्वविशिष्टसमवाय अनयोगिकत्वस्य रक्तघटे अभावात् तत्र न श्यामवत्ता बुद्धिः तत्र अस्माकं प्रतीयते वैशिष्ट्यस्य अनित्यत्वे तु अनन्तवैशिष्ट्यकल्पने तत्रैव गौरवम् वैशिष्ट्यस्य अनित्यत्वे ध्वंसप्रागभाव अन्यतरप्रतियोगित्व अंगीकारपक्षे अनन्तवैशिष्ट्यकल्पने उत्पत्तिविनाशप्रयुक्त असङ्ख्यविशिष्टकल्पना तत्र कर्तव्यं भवति अतः तत्र गौरवमेव भवति इत्थं च तत्तत्कालीनं तत्तत् भूतलादिकं तत्तदभावानां सम्बन्धः इति तत्तत्कालीनम् इत्युक्ते यस्मिन् काले यत्र भूतलादो घटः नास्ति तत्र घटाभाववत् भूतलम् इति ज्ञानं तत्कालीनं भवति तदेव तत्तद्भूतलादिकं यत्र भूतले घटाभावबुद्धिः तद् भूतलादिकं तत्तदभावानां यस्य अभावस्य बुद्धिः तस्य अभावस्य सम्बन्धः अधिकरणात्मकः एव स्वरूपसम्बन्धः इति स्वीक्रियते एवं नैयायिकैः अतिरिक्ततया अभावकल्पने अभावपदार्थकल्पनेन अस्माकम् एकः किं सिद्ध्यति इत्युक्ते अनन्तकल्पनायाः गौरवं नास्ति लघुरूपं भवति इति प्रथमं प्रयोजनं भवति द्वितीयं प्रयोजनं किं भवति इत्युक्ते तत्र अस्माकम् आधार आधेयभावः अस्माकम् उपपद्यते तेन प्रत्यक्षत्वमपि भवति इति प्रयोजनं सिद्ध्यति अस्माकम् अतः अभावपदार्थः अतिरिक्ततया कल्प्यते धन्यवादाः नमस्काराः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् श्रीगुरुभ्यो नमो नमः।